अथात आष्टोतनाञ्जनविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। सर्वेषामक्षिरोगाणाम् आदावाश्चोतनं हितम् रुक्तोदकण्डूघर्षाश्रु दाहरागनिबर्हणम् सर्वेषामक्षिरोगाणामादावाश्चोतनं हितम् रुक्तोदकण्डूघर्षाश्रुदाहरागनिबर्हणम् सर्वेषामक्षिरोगाणामादावाश्चोतनं हितम् रुक्तोदकण्डूघर्षाश्रुदाहरागनिबर्हणम् उष्णं वाते कफे कोष्णम् तच्छीतं रक्तपित्तयोः निवातस्थस्य वामेन पाणिनोन्मील्यलोचनम् उष्णं वाते कफे कोष्णं तच्छीतं रक्तपित्तयोः निवातस्थस्य वामेन पाणिनोन्मील्यलोचनम् उष्णं वाते कफे कोष्णं तच्छीतं रक्तपित्तयोः निवातस्थस्य वामेन पाणिनोन्मील्यलोचनम् शुक्तौ प्रलम्बयान्येन पिचुवर्त्याकनीनिके दश द्वादश वा व्यङ्गुलादवसेचयेत् शुक्तौ प्रलम्बयान्येन पिचुवर्त्याकनीनिके दश द्वादश वा बिन्दून् व्यङ्गुलादवसेचयेत् शुक्तौ प्रलम्बयान्येन पिचुवर्त्याकनीनिके दश द्वादश वा बिन्दून् व्यङ्गुलादवसेचयेत् ततः प्रमृज्य मृदुना चैलेन कफवातयोः अन्येन कोष्णपानीय द्रुतेन स्वेदयेन् मृदु ततः प्रमृज्य मृदुना चैलेन कफवातयोः अन्येन कोष्णपानीय प्लुतेन स्वेदयेन् मृदु ततः प्रमृज्य मृदुना चैलेन कफवातयोः अन्येन कोष्णपानीय प्लुतेन स्वेदयेन् मृदु ततः प्रमृज्य मृदुना चैलेन कफवातयोः अन्येन कोष्णपानीय प्लुतेन स्वेदयेन् मृदु अत्युष्णतीक्ष्णं मृग्राग दृङ्नाशायाक्षिसेचनम् अतिशीतं तु कुरुते निस्तोदस्तम्भवेदनाः
अत्युष्णतीक्ष्णं मृग्रागदृङ्नाशायाक्षिसेचनम् अत्युष्णतीक्ष्णं मृग्रागदृङ्नाशायाक्षिसेचनम् अतिशीतं तु कुरुते निस्तोदस्तम्भवेदनाः अतिशीतं तु कुरुते निस्तोदस्तम्भवेदनाः अत्युष्णतीक्ष्णं मृग्रागदृङ्नाशायाक्षिसेचनम् अतिशीतं तु कुरुते निस्तोदस्तम्भवेदनाः अत्युष्णतीक्ष्णं मृग्रागदृङ्नाशायाक्षिसेचनम् अतिशीतं तु कुरुते निस्तोदस्तम्भवेदनाः कषायवर्त्मतां घर्षम् कृच्छ्रादुन्मेषणं बहु विकारवृद्धिमत्यल्पम् संरम्भमपरिसृतम् कषायवर्त्मतां घर्षं कृच्छ्रादुन्मेषणं बहु विकारवृद्धिमत्यल्पं संरम्भमपरिसृतम् कषायवर्त्मतां घर्षं कृच्छ्रादुन्मेषणं बहु विकारवृद्धिमत्यल्पं संरम्भमपरिसृतम् कषायवर्त्मतां घर्षं कृच्छ्रादुन्मेषणं बहु विकारवृद्धिमत्यल्पं संरम्भमपरिसृतम् गत्वा सन्धिशिरोघ्राण मुखस्रोतांसि भेषजम् ऊर्ध्वगान्नयने न्यस्तम् अपवर्तयते मलान् गत्वा सन्धिशिरोघ्राण मुखस्रोतांसि भेषजम् ऊर्ध्वगान्नयने न्यस्तमपवर्तयते मलान् गत्वा सन्धिशिरोघ्राण मुखस्रोतांसि भेषजम् ऊर्ध्वगान्नयने न्यस्तमपवर्तयते मलान् गत्वा सन्धिशिरोघ्राण मुखस्रोतांसि भेषजम् ऊर्ध्वगान्नयने न्यस्तमपवर्तयते मलान् अथाञ्जनं शुद्धतनोः नेत्रमात्राश्रये मले पक्वलिङ्गेऽल्पशोभाति कण्डूपैथिल्यलक्षिते अथाञ्जनं शुद्धतनोर्नेत्रमात्राश्रये मले पक्वलिङ्गेऽल्पशोभाति कण्डूपैथिल्यलक्षिते अथाञ्जनं शुद्धतनोर्नेत्रमात्राश्रये मले पक्वलिङ्गेऽल्पशोभाति कण्डूपैथिल्यलक्षिते अथाञ्जनं शुद्धतनोर्नेत्रमात्राश्रये मले पक्वलिङ्गेऽल्पशोभाति कण्डूपैथिल्यलक्षिते मन्दघर्षाश्रुरागेक्ष्मि प्रयोज्यं घनदूषिके आर्ते पित्तकफासृग्भिः मारुतेन विशेषतः मन्दघर्षाश्रुरागेक्ष्मि प्रयोज्यं घनदूषिके आर्ते पित्तकफासृग्भिर्मारुतेन विशेषतः मन्दघर्षाश्रुरागेक्ष्मि प्रयोज्यं घनदूषिके आर्ते पित्तकफासृग्भिर्मारुतेन विशेषतः मन्दघर्षाश्रुरागेक्ष्मि प्रयोज्यं घनदूषिके
आर्ते पित्तकफासृग्भिर्मारुतेन विशेषतः लेखनं रोपणं दृष्टि लेखनं रोपणं दृष्टि प्रसादनमिति त्रिधा प्रसादनमिति त्रिधा अञ्जनं लेखनं तत्र अञ्जनं लेखनं तत्र कषायां लपटूषणैः कषायां लपटूषणैः लेखनं रोपणं दृष्टिप्रसादनमिति त्रिधा लेखनं रोपणं दृष्टिप्रसादनमिति त्रिधा अञ्जनं लेखनं तत्र कषायां लपटूषणैः अञ्जनं लेखनं तत्र कषायां लपटूषणैः लेखनं रोपणं दृष्टिप्रसादनमिति त्रिधा अञ्जनं लेखनं तत्र कषायां लपटूषणैः लेखनं रोपणं दृष्टिप्रसादनमिति त्रिधा अञ्जनं लेखनं तत्र कषायां लपटूषणैः रोपणं तिक्तकैर्द्रव्यैः रोपणं तिक्तकैर्द्रव्यैः स्वादुशीतैः प्रसादनम् स्वादुशीतैः प्रसादनम् तीक्ष्णाञ्जनाभिसन्तप्ते तीक्ष्णाञ्जनाभिसन्तप्ते नयने तत्प्रसादनम् नयने तत्प्रसादनम् रोपणं तिक्तकैर्द्रव्यैः स्वादुशीतैः प्रसादनम् रोपणं तिक्तकैर्द्रव्यैः स्वादुशीतैः प्रसादनम् तीक्ष्णाञ्जनाभिसन्तप्ते नयने तत्प्रसादनम् तीक्ष्णाञ्जनाभिसन्तप्ते नयने तत्प्रसादनम् रोपणं तिक्तकैर्द्रव्यैः स्वादुशीतैः प्रसादनम् तीक्ष्णाञ्जनाभिसन्तप्ते नयने तत्प्रसादनम् रोपणं तिक्तकैर्द्रव्यैः स्वादुशीतैः प्रसादनम् तीक्ष्णाञ्जनाभिसन्तप्ते नयने तत्प्रसादनम् प्रयुज्यमानं लभते प्रयुज्यमानं लभते प्रत्यञ्जनसमाह्वयम् प्रत्यञ्जनसमाह्वयम् दशाङ्गुलातनुर्मध्ये दशाङ्गुलातनुर्मध्ये शलाकामुकुलानना शलाकामुकुलानना प्रयुज्यमानं लभते प्रत्यञ्जनसमाह्वयम् प्रयुज्यमानं लभते प्रत्यञ्जनसमाह्वयम् दशाङ्गुलातनुर्मध्ये शलाकामुकुलानना दशाङ्गुलातनुर्मध्ये शलाकामुकुलानना प्रयुज्यमानं लभते प्रत्यञ्जनसमाह्वयम् दशाङ्गुलातनुर्मध्ये शलाकामुकुलानना प्रयुज्यमानं लभते प्रत्यञ्जनसमाह्वयम् दशाङ्गुलातनुर्मध्ये शलाकामुकुलानना प्रशस्तालेखने ताम्री प्रशस्तालेखने ताम्री रोपणे काललोहजा रोपणे काललोहजा अङ्गुली च सुवर्णोत्था अङ्गुली च सुवर्णोत्था रूप्यजा च प्रसादने रूप्यजा च प्रसादने प्रशस्तालेखने ताम्री रोपणे काललोहजा प्रशस्तालेखने ताम्री रोपणे काललोहजा अङ्गुली च सुवर्णोत्था रूप्यजा च प्रसादने अङ्गुली च सुवर्णोत्था रूप्यजा च प्रसादने प्रशस्तालेखने ताम्री रोपणे काललोहजा अङ्गुली च सुवर्णोत्था रूप्यजा च प्रसादने प्रशस्तालेखने ताम्री रोपणे काललोहजा अङ्गुली च सुवर्णोत्था रूप्यजा च प्रसादने पिण्डोरसक्रियाचूर्णः पिण्डोरसक्रियाचूर्णः त्रिधैवाञ्जनकल्पना त्रिधैवाञ्जनकल्पना गुरौ मध्ये लघौ दोषे गुरौ मध्ये लघौ दोषे तां क्रमेण प्रयोजयेत् तां क्रमेण प्रयोजयेत् पिण्डोरसक्रियाचूर्णस्त्रिधैवाञ्जनकल्पनात्
पिण्डोरसक्रिया चूर्णस्त्रिधैवाञ्जनकल्पना गुरौ मध्ये लघौ दोषे तां क्रमेण प्रयोजयेत् गुरौ मध्ये लघौ दोषे तां क्रमेण प्रयोजयेत् पिण्डोरसक्रिया चूर्णस्त्रिधैवाञ्जनकल्पना गुरौ मध्ये लघौ दोषे तां क्रमेण प्रयोजयेत् पिण्डोरसक्रिया चूर्णस्त्रिधैवाञ्जनकल्पना गुरौ मध्ये लघौ दोषे तां क्रमेण प्रयोजयेत् हरेणुमात्रा पिण्डस्य नुमात्रा पिण्डस्य वेल्लमात्रा रसक्रिया वेल्लमात्रा रसक्रिया तीक्ष्णस्य द्विगुणं तस्य तीक्ष्णस्य द्विगुणं तस्य मृदुनश्चूर्णितस्य च मृदुनश्चूर्णितस्य च हरेणुमात्रा पिण्डस्य वेल्लमात्रा रसक्रिया हरेणुमात्रा पिण्डस्य वेल्लमात्रा रसक्रिया तीक्ष्णस्य द्विगुणं तस्य मृदुनश्चूर्णितस्य च तीक्ष्णस्य द्विगुणं तस्य मृदुनश्चूर्णितस्य च हरेणुमात्रा पिण्डस्य वेल्लमात्रा रसक्रिया तीक्ष्णस्य द्विगुणं तस्य मृदुनश्चूर्णितस्य च हरेणुमात्रा पिण्डस्य वेल्लमात्रा रसक्रिया तीक्ष्णस्य द्विगुणं तस्य मृदुनश्चूर्णितस्य च द्वेषलाकेतु तीक्ष्णस्य द्वेषलाकेतु तीक्ष्णस्य तिस्रस्तदितरस्य च तिस्रस्तदितरस्य च निशिस्वप्नेन मध्याह्ने निशिस्वप्नेन मध्याह्ने ग्लानेनोष्णगभस्तिभिः म्लानेनोष्णगभस्तिभिः द्वेषलाकेतु तीक्ष्णस्य तिस्रस्तदितरस्य च द्वेषलाकेतु तीक्ष्णस्य तिस्रस्तदितरस्य च निशिस्वप्नेन मध्याह्ने म्लानेनोष्णगभस्तिभिः निशिस्वप्नेन मध्याह्ने म्लानेनोष्णगभस्तिभिः द्वेषलाकेतु तीक्ष्णस्य तिस्रस्तदितरस्य च निशिस्वप्नेन मध्याह्ने म्लानेनोष्णगभस्तिभिः द्वेषलाकेतु तीक्ष्णस्य तिस्रस्तदितरस्य च निशिस्वप्नेन मध्याह्ने म्लानेनोष्णगभस्तिभिः अक्षिरोगाय दोषा स्युः अक्षिरोगाय दोषा स्युः वर्धितोत्पीडितद्रुताः वर्धितोत्पीडितद्रुताः प्रातः सायं च तच्छान्त्यै प्रातः सायं च तच्छान्त्यै व्यभ्रेर्केतोञ्जयेत् सदा व्यभ्रेर्केतोञ्जयेत् सदा अक्षिरोगाय दोषा स्युर्वर्धितोत्पीडितद्रुताः अक्षिरोगाय दोषा स्युर्वर्धितोत्पीडितद्रुताः प्रातः सायं च तच्छान्त्यै व्यभ्रेर्केतोञ्जयेत् सदा प्रातः सायं च तच्छान्त्यै व्यभ्रेर्केतोञ्जयेत् सदा अक्षिरोगाय दोषा स्युर्वर्धितोत्पीडितद्रुताः प्रातः सायं च तच्छान्त्यै व्यभ्रेर्केतोञ्जयेत् सदा अक्षिरोगाय दोषा स्युर्वर्धितोत्पीडितद्रुताः प्रातः सायं च तच्छान्त्यै व्यभ्रेर्केतोञ्जयेत् सदा वदन्त्यन्ये तु न दिवा वदन्त्यन्ये तु न दिवा प्रयोज्यं तीक्ष्णमञ्जनम् प्रयोज्यं तीक्ष्णमञ्जनम् विरेकदुर्बलं चक्षुः विरेकदुर्बलं चक्षुः आदित्यं प्राप्य सीदति आदित्यं प्राप्य सीदति वदन्त्यन्ये तु न दिवा प्रयोज्यं तीक्ष्णमञ्जनम् वदन्त्यन्ये तु न दिवा प्रयोज्यं तीक्ष्णमञ्जनम् विरेकदुर्बलं चक्षुरादित्यं प्राप्य सीदति विरेकदुर्बलं चक्षुरादित्यं प्राप्य सीदति वदन्त्यन्ये तु न दिवा प्रयोज्यं तीक्ष्णमञ्जनम् विरेकदुर्बलं चक्षुरादित्यं प्राप्य सीदति वदन्त्यन्ये तु न दिवा प्रयोज्यं तीक्ष्णमञ्जनम्
विरेकदुर्बलं चक्षुरादित्यं प्राप्य सीदति स्वप्नेन रात्रौ कालस्य स्वप्नेन रात्रौ कालस्य सौम्यत्वेन च तर्पिता सौम्यत्वेन च तर्पिता शीतसाज्ञादृगाग्नेयी शीतसात्म्यादृगाग्नेयी स्थिरतां लभते पुनः स्थिरतां लभते पुनः स्वप्नेन रात्रौ कालस्य सौम्यत्वेन च तर्पिता स्वप्नेन रात्रौ कालस्य सौम्यत्वेन च तर्पिता शीतसाज्ञादृगाग्नेयी स्थिरतां लभते पुनः शीतसात्म्यादृगाग्नेयी स्थिरतां लभते पुनः स्वप्नेन रात्रौ कालस्य सौम्यत्वेन च तर्पिता शीतसाज्ञादृगाग्नेयी स्थिरतां लभते पुनः स्वप्नेन रात्रौ कालस्य सौम्यत्वेन च तर्पिता शीतसात्म्यादृगाग्नेयी स्थिरतां लभते पुनः अत्युद्रिक्ते बलासेतु अत्युद्रिक्ते बलासेतु लेखनीयेऽथवा गदे लेखनीयेऽथवा गदे काममह्यपि नात्युष्णे काममह्यपि नात्युष्णे तीक्ष्णमक्ष्णिप्रयोजयेत् तीक्ष्णमक्ष्णिप्रयोजयेत् अत्युद्रिक्ते बलासेतु लेखनीयेऽथवा गदे अत्युद्रिक्ते बलासेतु लेखनीयेऽथवा गदे काममह्यपि नात्युष्णे तीक्ष्णमक्ष्णिप्रयोजयेत् काममह्यपि नात्युष्णे तीक्ष्णमक्ष्णिप्रयोजयेत् अत्युद्रिक्ते बलासेतु लेखनीयेऽथवा गदे काममह्यपि नात्युष्णे तीक्ष्णमक्ष्णिप्रयोजयेत् अत्युद्रिक्ते बलासेतु लेखनीयेऽथवा गदे काममह्यपि नात्युष्णे तीक्ष्णमक्ष्णिप्रयोजयेत् अश्मनो जन्मलोहस्य अश्मनो जन्मलोहस्य तत एव च तीक्ष्णता तत एव च तीक्ष्णता उपघातोऽपि तेनैव उपघातोऽपि तेनैव तथा नेत्रस्य तेजसः तथा नेत्रस्य तेजसः अश्मनो जन्मलोहस्य तत एव च तीक्ष्णता अश्मनो जन्मलोहस्य तत एव च तीक्ष्णता उपघातोऽपि तेनैव तथा नेत्रस्य तेजसः उपघातोऽपि तेनैव तथा नेत्रस्य तेजसः अश्मनो जन्मलोहस्य तत एव च तीक्ष्णता उपघातोऽपि तेनैव तथा नेत्रस्य तेजसः अश्मनो जन्मलोहस्य तत एव च तीक्ष्णता उपघातोऽपि तेनैव तथा नेत्रस्य तेजसः न रात्रावपि शीतेति न रात्रावपि शीतेति नेत्रे तीक्ष्णाञ्जनं हितम् नेत्रे तीक्ष्णाञ्जनं हितम् दोषमस्रावयेत्स्तब्धम् दोषमस्रावयेत्स्तब्धम् कण्डूजाड्यादिकारितत् कण्डूजाड्यादिकारितत् न रात्रावपि शीतेति नेत्रे तीक्ष्णाञ्जनं हितम् न रात्रावपि शीतेति नेत्रे तीक्ष्णाञ्जनं हितम् दोषमस्रावयेत्स्तब्धम् कण्डूजाड्यादिकारितत् दोषमस्रावयेत्स्तब्धम् कण्डूजाड्यादिकारितत् न रात्रावपि शीतेति नेत्रे तीक्ष्णाञ्जनं हितम् दोषमस्रावयेत्स्तब्धम् कण्डूजाड्यादिकारितत् न रात्रावपि शीतेति नेत्रे तीक्ष्णाञ्जनं हितम् दोषमस्रावयेत्स्तब्धम् कण्डूजाड्यादिकारितत् नाञ्जयेद्भीतवमित नाञ्जयेद्भीतवमित विरिक्ताशितवेगिते विरिक्ताशितवेगिते क्रुद्धज्वरिततान्ताक्षि क्रुद्धज्वरिततान्ताक्षि शिरोरुक्षोकजागरे शिरोरुक्षोकजागरे
नाञ्जयेद्भीतवमितविरिक्ताशितवेगिते नाञ्जयेद्भीतवमितविरिक्ताशितवेगिते क्रुद्धज्वरिततान्ताक्षिशिरोरुक्षोकजागरे क्रुद्धज्वरिततान्ताक्षिशिरोरुक्षोकजागरे नाञ्जयेद्भीतवमितविरिक्ताशितवेगिते क्रुद्धज्वरिततान्ताक्षिशिरोरुक्षोकजागरे नाञ्जयेद्भीतवमितविरिक्ताशितवेगिते क्रुद्धज्वरिततान्ताक्षिशिरोरुक्षोकजागरे अदृष्टेऽर्के शिरस्नाते अदृष्टेऽर्के शिरस्नाते पीतयोर्धूममद्ययोः पीतयोर्धूममद्ययोः अजीर्णेऽग्न्यर्कसन्तप्ते अजीर्णेऽग्न्यर्कसन्तप्ते दिवा सुप्ते पिपासिते दिवा सुप्ते पिपासिते अदृष्टेऽर्के शिरस्नाते पीतयोर्धूममद्ययोः अदृष्टेऽर्के शिरस्नाते पीतयोर्धूममद्ययोः अजीर्णेऽग्न्यर्कसन्तप्ते दिवा सुप्ते पिपासिते अजीर्णेऽग्न्यर्कसन्तप्ते दिवा सुप्ते पिपासिते अदृष्टेऽर्के शिरस्नाते पीतयोर्धूममद्ययोः अजीर्णेऽग्न्यर्कसन्तप्ते दिवा सुप्ते पिपासिते अदृष्टेऽर्के शिरस्नाते पीतयोर्धूममद्ययोः अजीर्णेऽग्न्यर्कसन्तप्ते दिवा सुप्ते पिपासिते अतितीक्ष्णमृदुस्तोक अतितीक्ष्णमृदुस्तोक बह्वच्छघनकर्कशम् बह्वच्छघनकर्कशम् अत्यर्थशीतलं तप्तम् अत्यर्थशीतलं तप्तम् अञ्जनं नावचारयेत् अञ्जनं नावचारयेत् अतितीक्ष्णमृदुस्तोक बह्वच्छघनकर्कशम् अतितीक्ष्णमृदुस्तोक बह्वच्छघनकर्कशम् अत्यर्थशीतलं तप्तमञ्जनं नावचारयेत् अत्यर्थशीतलं तप्तमञ्जनं नावचारयेत् अतितीक्ष्णमृदुस्तोक बह्वच्छघनकर्कशम् अत्यर्थशीतलं तप्तमञ्जनं नावचारयेत् अतितीक्ष्णमृदुस्तोक बह्वच्छघनकर्कशम् अत्यर्थशीतलं तप्तमञ्जनं नावचारयेत् अथानुन्मीलयन् दृष्टिम् अथानुन्मीलयन् दृष्टिम् अन्तः सञ्चारयेच्छनैः अन्तः सञ्चारयेच्छनैः अञ्जिते वर्त्मनि किञ्चित् अञ्जिते वर्त्मनि किञ्चित् चालयेच्चैव मञ्जनम् चालयेच्चैव मञ्जनम् अथानुन्मीलयन् दृष्टिमन्तः सञ्चारयेच्छनैः अथानुन्मीलयन् दृष्टिमन्तः सञ्चारयेच्छनैः अञ्जिते वर्त्मनि किञ्चित् चालयेच्चैव मञ्जनम् अञ्जिते वर्त्मनि किञ्चित् चालयेच्चैव मञ्जनम् अथानुन्मीलयन् दृष्टिमन्तः सञ्चारयेच्छनैः अञ्जिते वर्त्मनि किञ्चित् चालयेच्चैव मञ्जनम् अथानुन्मीलयन् दृष्टिमन्तः सञ्चारयेच्छनैः अञ्जिते वर्त्मनि किञ्चित् चालयेच्चैव मञ्जनम् तीक्ष्णं व्याप्नोति सहसा तीक्ष्णं व्याप्नोति सहसा न चोन्मेषनिमेषणम् न चोन्मेषनिमेषणम् निष्पीडनं च वर्त्मभ्याम् निष्पीडनं च वर्त्मभ्याम् क्षालनं वा समाचरेत् क्षालनं वा समाचरेत् तीक्ष्णं व्याप्नोति सहसा न चोन्मेषनिमेषणम् तीक्ष्णं व्याप्नोति सहसा न चोन्मेषनिमेषणम् निष्पीडनं च वर्त्मभ्याम् क्षालनं वा समाचरेत् निष्पीडनं च वर्त्मभ्याम् क्षालनं वा समाचरेत् तीक्ष्णं व्याप्नोति सहसा न चोन्मेषनिमेषणम्
निष्पीडनं च वर्त्मभ्यां क्षालनं वा समाचरेत् तीक्ष्णं व्याप्नोति सहसा न चोन्मेषनिमेषणम् निष्पीडनं च वर्त्मभ्यां क्षालनं वा समाचरेत् अपेतौषधसंरम्भम् निर्वृतं नयनं यदा व्याधिदोषर्तु योग्याभिः अद्भिः प्रक्षालयेत्तदा अपेतौषधसंरम्भं निर्वृतं नयनं यदा व्याधिदोषर्तु योग्याभिरद्भिः प्रक्षालयेत्तदा अपेतौषधसंरम्भं निर्वृतं नयनं यदा व्याधिदोषर्तु योग्याभिरद्भिः प्रक्षालयेत्तदा अपेतौषधसंरम्भं निर्वृतं नयनं यदा व्याधिदोषर्तु योग्याभिरद्भिः प्रक्षालयेत्तदा दक्षिणाङ्गुष्ठकेनाक्षि ततो वामं सवाससा ऊर्ध्ववर्त्मनि सङ्गृह्य शोध्यं वामेन चेतरत् दक्षिणाङ्गुष्ठकेनाक्षि ततो वामं सवाससा ऊर्ध्ववर्त्मनि सङ्गृह्य शोध्यं वामेन चेतरत् दक्षिणाङ्गुष्ठकेनाक्षि ततो वामं सवाससा ऊर्ध्ववर्त्मनि सङ्गृह्य शोध्यं वामेन चेतरत् दक्षिणाङ्गुष्ठकेनाक्षि ततो वामं सवाससा ऊर्ध्ववर्त्मनि सङ्गृह्य शोध्यं वामेन चेतरत् वर्त्मप्राप्तोऽञ्जनाद्दोषः रोगान् कुर्यादतोऽन्यथा कण्डूजाड्येञ्जनं तीक्ष्णं धूमं वा योजयेत् पुनः वर्त्मप्राप्तोऽञ्जनाद्दोषो रोगान् कुर्यादतोऽन्यथा कण्डूजाड्येञ्जनं तीक्ष्णं धूमं वा योजयेत् पुनः वर्त्मप्राप्तोऽञ्जनाद्दोषो रोगान् कुर्यादतोऽन्यथा कण्डूजाड्येञ्जनं तीक्ष्णं धूमं वा योजयेत् पुनः वर्त्मप्राप्तोऽञ्जनाद्दोषो रोगान् कुर्यादतोऽन्यथा कण्डूजाड्येञ्जनं तीक्ष्णं धूमं वा योजयेत् पुनः तीक्ष्णाञ्जनाभितप्ते तु चूर्णं प्रत्यञ्जनं हिमम् तीक्ष्णाञ्जनाभितप्ते तु चूर्णं प्रत्यञ्जनं हिमम् इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थान आश्चोतनाञ्जनविधिर्नाम 3 विंशोऽध्यायः।